इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। दिल्लीप्रदेशस्य मुख्यमन्त्री रेखा गुप्ता अस्मै सत्राय 1,00,00,000 व्ययाय पत्रकं प्रस्तुतवती। महिला समृद्धि योजनायै 1,50 कोटि रूप्यकाणि, आयुष्मान योजनायै 2,000 कोटितोऽधिकरूप्यकाणि, मार्गादिभ्यश्च 38 कोटितोऽधिकानि रूप्यकाणि आवंटितानि सन्ति। लोकसभया अस्मै वर्षाय वित्तविधेयकम् अंगीकृतम्। राज्यसभायाः सभापतिना जगदीप धनखडेन अद्य सदनस्य नेतॄणां समुपवेशनं दिल्ली उच्च न्यायालयस्य न्यायाधीशस्य यशवन्त वर्मणः गृहात् निगृहीत धनप्रकरणे चर्चार्थम् आकारितमस्ति। छत्तीसगढ़स्य दन्तेवाड़ा जनपदे अद्य सुरक्षाबलैः सह संघर्षे 3 माओवादिनः मृताः। अपि च इंडियन प्रीमियर लीग इत्याख्यायां क्रिकेट क्रीडास्पर्धा मालिकायां गुजरात टाइटन्स इति दलस्य सामुख्यं सन्ध्यायामद्य पंजाब किंग्स इति दलेन सह भविष्यति। अथ वार्ताः विशदीकृत्य। दिल्ली प्रदेशस्य मुख्यमन्त्री रेखा गुप्ता इत्येषाद्य विधानसभायाम् अस्य वित्तवर्षस्य स्वसर्वकारस्य आयव्ययपत्रकं प्रकाशितवती। मुख्यमन्त्रिणः पार्श्वे वित्तमन्त्रालयस्यापि कार्यभारमस्ति। एषः भाजपा नेतृत्वयुतस्य दिल्ल्याः नवनिर्वाचित सर्वकारस्य प्रथमः आयव्ययकः वर्तते। सदने रेखा गुप्ता इत्यनया प्रोदीरितं यत् 1,00,000 कोटि रूप्यकाणाम् आयव्ययके दिल्लीराज्यस्य विविधक्षेत्राणां विकासाय उन्नतये च अधिकं बलं प्रदत्तमस्ति। मुख्यमन्त्रिणा समुद्घोषितं यत् अस्मिन् आयव्ययके 28,000 कोटितोऽप्यधिकरूप्यकाणां परिव्ययार्थं प्रावधानमस्ति, यत्तु गतवर्षापेक्षया प्रायः द्विगुणितं विद्यते। दिल्ली सर्वकारेण महिला योजनान्तर्गतम् आयव्ययके 1,50 कोटि रूप्यकाणां प्रावधानं विहितमस्ति। कि इस विजन के साथ इसी के अनुरूप हमने घोषणा की थी कि दिल्ली की गरीब महिलाओं को प्रति माह 2,500 रुपए उपलब्ध कराए जाएंगे। और मुझे ये बताते हुए अत्यंत खुशी है कि न केवल इस योजना को महिला समृद्धि योजना के तौर पे लागू करने का फैसला 2025-26 में इसके हेड में हमने 5,100 करोड़ रुपए का प्रस्तावित प्रावधान किया है। रेखा गुप्ता इत्यनया घोषितं यत् सर्वकारेण राष्ट्रिय राजधान्याः विभिन्नेषु क्षेत्रेषु अटल कैंटीन इत्येतेषां स्थापनार्थं 100 कोटि रूप्यकाणामपि प्रावधानं विहितम्। आर्थिक रूप से कमजोर वर्गों को खाद्य सुरक्षा बढ़ाने और पोषण की स्थिति में सुधार लाने के लिए हम स्वर्गीय श्री अटल बिहारी वाजपेयी जी जन्म शताब्दी वर्ष है, दिल्ली में जन्म शताब्दी वर्ष पे 100 जगहों पे अटल कैंटीन खोली जाएगी और उस मद में 100 करोड़ रुपए का प्रावधान किया गया है। स्वीयाय व्ययकस्य ऐतिहासिकत्वं प्रतिपादयन्त्या तया प्रोक्तं यत् एषः केवलं वित्तीयलेखः नास्ति, अपितु विकृतार्थिकव्यवस्थातः विकसित दिल्लीप्रदेशत्वेन परिवर्तनार्थम् आयव्ययकः वर्तते। दिल्ली विधानसभायाः सत्रमिदम् अस्य मासस्य 28 दिनाङ्कं यावत् प्रचलिष्यति। लोकसभया अस्मै वर्षाय वित्तविधेयकम् अंगीकृतम्। विधेयकस्यास्य उद्देश्यमस्ति यत् अस्मै वित्तसत्राय केन्द्रप्रशासनस्य वित्तीय प्रस्तावानां प्रभावीकरणम् इति। विधेयकेऽस्मिन् चलायमानायाः चर्चायाः प्रत्युत्तरे वित्तमन्त्रिणा निर्मला सीतारामन् इत्यनया प्रोक्तं यत् वित्तविधेयकमिदं करदातॄणां सम्मानेन सह व्यापारमपि सरलीकरणदिशि अभूतपूर्वं योगदानं प्रददाति इति। We have done a lot of major steps through this finance bill. It's actually a bill which aims to provide tax certainty. It rationalizes a lot of provisions which are towards ease of doing business and also provides unprecedented tax relief in honor of the taxpayers of this country. तया उक्तं यत् नूतन कर व्यवस्थान्तर्गतं 12 लक्ष रूप्यकान्तं यावत् आय कथमपि कराधानं न स्वीकरिष्यते। श्रीमत्या सीतारामन् इत्यनया घोषणा कृता यत् नूतने आयकर विधेयके अग्रिम प्रावृट् सत्रे चर्चायाः सम्भावना अस्तीति। मन्त्रिणा उक्तं यत् देशीयजनानाम् अपेक्षानुरूपं 47,200 यावत् विकसित भारतस्य लक्ष्यानुसारं केन्द्रप्रशासनेन अनेन वित्तविधेयकमाध्यमेन अनेके पदक्षेपाः समुत्थापिताः सन्ति।
श्रीमत्या सीतारामन इत्यनया प्रोक्तं यत् सीम्नः शुल्केन सम्बन्धितस्य विधेयकस्य उद्देश्यमस्ति यत् शुल्क प्रत्यावर्तनस्य समस्यायाः निवृत्त्यै टैरिफ इत्यस्य प्रारूपं युक्तियुतं करणमिति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीयतन्त्रांशेऽपि समुपलब्धो भविष्यति। राज्यसभायाः सभापतिना जगदीप धनखडेन अद्य सन्ध्यायां सदनस्य नेतॄणां समुपवेशनम् आकारितमस्ति। उपवेशनेऽस्मिन् दिल्ली उच्चन्यायालयस्य न्यायाधीशस्य यशवन्तवर्मणः गृहात् निगृहीतधनप्रकरणे चर्चा चर्चिष्यते। सभापतिना प्रकरणमिमं गम्भीरतमम् अस्तीति ब्रुवता एतत् संसदः सम्प्रभुता सर्वोच्चता प्रासङ्गिकता इत्येताभ्याभिसमं संयुक्तमस्तीति उक्तम्। तेन प्रकरणेऽस्मिन् जवेन कार्याचरणाय मुख्यन्यायाधीशस्य प्रशंसा कृता। तेन एतदपि उक्तं यत् प्रकरणस्यास्य समाधानाय सार्थकी चर्चा भविष्यति इति। That for the first time in unprecedented manner, the Chief Justice of India took the initiative to put everything in public domain. But then a suggestion emanated from leader of the opposition and agreed by leader of the house that the issue needs to be deliberated at my instance with the floor leaders. I have scheduled a meeting after seeking convenience at 4:30 p.m. today with the floor leaders as suggested by leader of the opposition and agreed to by leader of the house, and timing has also been indicated to the concerned. प्रसङ्गेऽस्मिन् राज्यसभायां विपक्षस्य नेत्रा मल्लिकार्जुन खड़गे इत्यमुना उपवेशनस्यास्य समाह्वानाय सभापतिनः निर्णयस्य स्वागतं विहितम्। कांग्रेस दलस्य सांसदेन तिवारी मनीषेण दिल्ली उच्चन्यायालयस्य न्यायाधीशस्य यशवन्तवर्मणः गृहात् सम्प्राप्त साक्षाद्धन प्रकरणे केन्द्रीय विधिमन्त्रिणा लोकसभायां वक्तव्यं दातव्यमिति अपेक्षा कृतास्ति। संसदः बहिः वार्ताहरैः सह भाषमाणः श्रीमनीषः उक्तवान् यत् अस्मात् प्रकरणादनन्तरं न्यायिकप्रक्रियया सम्बद्धाः जनाः आधिक्येन चिन्तिताः सन्ति। संसदि अद्य मनरेगा सम्बन्धित धनराशेः अप्रवर्तनम् आलक्ष्य लोकसभायां विरोधप्रदर्शनम् अभवत्, येन कार्यजातं स्थगितम्। प्रश्नकालक्रमे कांग्रेस डीएमके टीएमसीति विपक्षिदलानां सदस्यैः तमिलनाडु पश्चिम बंगालादिषु विपक्षि शासित राज्येषु अवशिष्ट धनराशिमालक्ष्य विरोधः प्रदर्शितः। पूरकप्रश्नानाम् उत्तरप्रदानसमये ग्रामीण विकास राज्यमन्त्रिणा चन्द्रशेखर पेम्मासानी इत्यमुना पश्चिम बंगाल राज्ये मनरेगा निधेः कथित दुरुपयोगार्थं सहैव योजनायाः क्रियान्वयने अनियमिततायै च प्रकाशः उपस्थापितः। केन्द्रीय ग्रामीण विकास मन्त्रिणा शिवराज सिंह चौहानेन कथितं यत् केन्द्र सर्वकारः श्रमिकेभ्यः लम्बित पारिश्रमिक प्रदानार्थं प्रतिबद्धोऽस्ति। तेन सबलं प्रोक्तं यत् सर्वकारः राज्येषु पक्षपातः नैव करोति। सहैव तेन तमिलनाडु पश्चिम बंगाल सर्वकाराभ्यां धनराशेः प्रवर्तनार्थं अनुपालन प्रतिवेदनस्य प्रस्तुतये च आग्रहः कृतः। अवधेयास्पदमिदं यत् मन्त्रिणः उत्तरेण असन्तुष्टो भूत्वा विपक्षी सदस्यैः सदने विरोध प्रदर्शनं कृतम्। छत्तीसगढ़स्य दन्तेवाड़ा जनपदे अद्य सुरक्षाबलैः सह संघर्षे 3 माओवादिनः मृताः। सूचनानुसारं सुरक्षाबलानां संयुक्तसमवायेन बीजापुर दन्तेवाड़ा जनपदयोः सीमावर्तिषु वनक्षेत्रेषु नक्सल प्रतिकाराभियानं प्रचालितम्। दन्तेवाड़ायाः आरक्षकाधीक्षकेन गौरव राय इत्यमुना वार्ताहरैः सह संवादक्रमे विज्ञापितं यत् माओवादिनाम् उपस्थितेः सूचना सम्प्राप्य अभियानस्यास्य योजना विनिर्मिता। इंडियन प्रीमियर लीग इत्याख्यायां क्रिकेट क्रीडास्पर्धा मालिकायां गुजरात टाइटन्स इति दलस्य सामुख्यं सन्ध्यायामद्य पंजाब किंग्स इति दलेन सह भविष्यति। संघर्षोऽयम् अहमदाबाद इत्यत्र 7:30 समारप्स्यते इति वार्ताः।